श्री विष्णु सहस्रनाम स्तोत्रम्। ओम श्री परमात्मने नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वती व्यासं ततो जयमुदीरयेत्। ओम अथ सकल सौभाग्यदायकं श्री विष्णु सहस्रनाम स्तोत्रम्। हरि ओम। शुक्लांबरधरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्या परिषद्या परःशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वसिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। ओम नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्यकं परायणं स्तुवन्तु कमर्चन्तः प्राप्नुयुर्मानवः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यन्ते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततो स्थितः। तमेव चार्चयन्तीत्य भक्त्या पुरुषमव्ययं ध्यायनस्तुवननमस्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णु सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञ लोकानाकीर्तिवर्धनं लोकनाथं महद्भुतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मो अधिकतमो मतः यद्भक्त्या पुण्डरीकाक्ष स्थवैर्चेन्नरवर सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानायव्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्ना सहस्रस्य वेदव्यासो महामुनिः छन्दो अनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिमासारुदयं तस्य शान्त्यर्थे विनियोज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। पूर्वन्यासः श्रीवेदव्यास उवाच ओम अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृताशुद्भवो भानुरिति बीजं देवकीनन्दनः सृष्टेति शक्तिः
उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्खवृन्नन्दकी चक्रिति कीलकं शङ्खध्वना गदाधर इत्यस्त्रं रथाङ्गपाणिरथक्षोभ्य इति नेत्रं त्रिसामा सामगः सामेति कवचम् आनन्दं परब्रह्मेति यौनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामस्तोत्रपाठे विनियोगः। अथ न्यासः। ॐ शिरसि देवर्व्यासर्षये नमः। मुखे अनुष्टुप् छन्दसे नमः। हृदि श्रीकृष्णपरमानन्ददेवताय नमः। गुह्ये अमृतांशुद्भवो भानुरिति बीजाय नमः। पादैर्योर्देवकीनन्दनः सृष्टेति शक्तये नमः। सर्वाङ्गे शङ्खवृन्नन्दकी चक्रिति कीलकाय नमः। करसम्पुटे मम श्रीकृष्णप्रीत्यर्थे जपे विनियोगः इति रुषादिन्यासः। अथ करन्यासः। ॐ विश्वं विष्णुर्वषट्कार इत्यङ्गुष्ठाभ्यां नमः। अमृतांशुद्भवो भानुरिति तजनिभ्यां नमः। ब्रह्मण्यो ब्रह्मकृद्ब्रह्मेति माध्यमाभ्यां नमः। सुवर्णाबिन्दुरक्षोभ्यो इत्यनामिकाभ्यां नमः। निमिषो अनिमिषः सृग्विति कनिष्ठिकाभ्यां नमः। रथाङ्गपाणिरक्षोभ्य इति करतलकरपृष्ठाभ्यां नमः इति करन्यासः। अथ षडङ्गन्यासः। ॐ विश्वं विष्णुर्वषट्कार इति हृदयाय नमः। अमृतांशुद्भवो भानुरिति शिरसे स्वाहा। ब्रह्मण्यो ब्रह्मकृद्ब्रह्मेति शिखाय वषट्। सुवर्णाबिन्दुरक्षोभ्यो इति कवचाय हुं। निमिषो अनिमिषः सृग्विति नेत्रत्रयाय वषट्। रथाङ्गपाणिरथक्षोभ्यो इत्यस्त्राय फट्। सुव्रतः सुमुखः सूक्ष्मेति ज्ञानाय हृदयाय नमः। सहस्रमूर्धा विश्वात्मेति ऐश्वराय शिरसे स्वाहा। सहस्रार्ची सप्तजिह्वेति शक्तौ शिखाय वषट्। त्रिसामा सामगः सामेति बलाय कवचाय हुं। रथाङ्गपाणिरक्षोभ्य इति तेजसे नेत्रत्रयाय वषट्। शार्ङ्गधन्वा गदाधर इति वीर्याय अस्त्राय फट्। ऋतुः सुदर्शनः काल इति भूर्भुवः सुवरोमिति दिग्बन्धः इति षडन्यासः। श्रीकृष्णप्रीत्यर्थे विष्णोदिव्यसहस्रनाम जपमहं करिष्ये इति सङ्कल्पः। अथ ध्यानम्। क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्कैत्से मौक्तिकाणा मालाकृप्तासनस्थः स्फटिकमणिनिमैर्मौक्तिकैर्मण्डिताङ्ग शुभैर्भैरभैरपरिविरचित्तैर्मुक्तिपीयूषवर्षः राणन्दीनः पुनीयादरी नलिनगदाशङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वीर्यदसूरनीलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशः शिरो दौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्तं यस्य विश्वं सुरनरखगगोगोभिगिगन्धर्वैर्दैत्यः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुवदे सर्वलोकैकनाथं नमः समस्तभूतानामधिभूताय बुभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रसकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं
सहारवक्षः स्थलकौस्तुभश्रियं नमामि विष्णुशिरसा चतुर्भुजं छायाया परिजातस्य हेमसिंहासनोपरि असिनमं दुर्दशा मम यताक्षमलङ्कृतं चन्द्राननं चतुर्बाहु श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्या सहितं कृष्णमाश्रये। स्तोत्रम्। हरि ओम्। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्भूतादिर्निर्धिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभु विश्वकर्मा मनुस्त्वष्टा स्थविष्ठा स्थविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रीककुब्धाम पवित्रमङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेतः प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धि सर्वदिरच्युतः वृषाकपीरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमनः सत्यः समात्मा असमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयौनि शुचिश्रवः अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवितकविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयौनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघः शुचिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यं सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् मेयात्मा महाद्रिदृक् महेश्वासो महीभर्ता श्रीनिवासः सतान् गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविन्दापतिः मरीचिर्धर्मणो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्यः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यं सत्यपराक्रमः निमिषो अनिमिषः सृग्विवाचस्पतिरुदारधिः अग्रनिर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् अवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अह संवर्तको वह्निर्नीलो धरणीधरः सुप्रसादः प्रसन्नात्मा भृग्विश्वभुव सत्कर्मा सत्कृतः साधुर्जनुर्नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टा शिष्टकृच्छुचिः
सिद्धार्था सिद्धसंकल्पा सिद्धिदा सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः क्षिपिविष्टः प्रकाशणः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापणः रुद्धस्पष्टाक्षरो मन्त्रश्चान्द्रुशूर्भास्करद्युति अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पवनो अनलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावर्तो नैकमयो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदन्तिजित इष्टो अविशिष्टा शिष्टेष्ठ शिखण्डी नहुषवृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपाणिधिरधिष्ठानम प्रमत्तः प्रतिष्ठितः स्कन्धः स्कन्धधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तार शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षणे लक्ष्मीवान् समिद्विजये विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थानः स्थानदो ध्रुवः परर्धि परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो अनयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्दोक्षजः ऋतुः सुदर्शनाकालः परमेष्ठी परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विन्नः स्थविष्ठो अभूर्धर्मयुपो महामखा नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सतान् गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नौकात्मानैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्ति नेमिः सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो अमृतपः सोमः पुरुजित्पुरुषसत्तमः विनयो जयः सत्यन्धो दाशरः सात्व ताम्पतिः विनियोजः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधीशयोऽन्तकः अजो महार्ह स्वभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः
श्रीपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत महावराहो गोविन्दा सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदः स्वाङ्गो अजितः कृष्णो दृढसङ्कर्षणो अच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामणः भगवान् भगहानन्दी वनमाली हलायुधा आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशूर्दारुणो द्रवीणप्रदः दिवस्प्रक सर्वद्रग्व्यासो वाचस्पतिरयौनिजः त्रिमासा सामगः साम निर्वाणं भेषजं भिषक संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभांगं शान्तिधा सृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा सांक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमन्तावरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधर श्रीकरः श्रेयः श्रीमालोकत्रयाश्रयः स्वक्षः स्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा अविधेयात्मा सत्कीर्षिच्छन्न संशयः उदीर्णः सर्वतक्षक्षूरनिशः श्वश्वतस्थिरः भूषयो भूषणो भूर्तिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरोध अप्रतिरथः प्रद्युम्नो अमितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देशवपुर्विष्णोरो अनन्तो धनञ्जयः ब्राह्मण्यो ब्रह्मकृदो ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहवी स्तव्यस्तवप्रियः स्तोत्रं स्तुतिस्तोता रणप्रियः पूर्णः पुरयिता पुण्यं पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वसुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो अनलः दर्पः दर्पदो द्रप्तो दुर्धरो अथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्तिः शताननः एकोनैकः सवः कः कियत् तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चंगनांगदी विरहा विषमः शून्यो घृताशीरचलश्चलः अमाणिमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो दुतिधरः सर्वशस्त्रमृतान्वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो अनिवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंग स्तुवन्तु स्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवा सुंदरा सुंदो रत्ननाभ सुलोचनः अर्को वाजसना शृंगी जयन्तः सर्वविजयी सुवर्णाबिन्दुरक्षोभ्यो सर्ववागीश्वरेश्वर महारुदो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः
अमृताशो अमृतवपु सर्वज्ञ सर्वतोमुखः सुलभा सुव्रता सिद्धा शत्रुजिच्छत्रुतापणः न्यग्रोधो अदुम्बरो अश्वत्थश्चाणुरान्द्री निषूदनः सहस्रार्ची सप्तजिह्ना सप्तैधा सप्तवाहनः अमूर्तिनघो अचिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कृशः स्थूलो गुणभृणीद्गुणो महान् अधृतः स्वधृतः स्वस्य प्राग्वंशो वंशवर्धनः भारभृतकथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षाम सुपर्णो वायुवाहनः धनुर्धनो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता अनियमो यमः सत्त्ववान् सात्विकः सत्यधर्मपरायणः अभिप्रायः प्रियार्होः प्रियकृतप्रीतिवर्धनः विहास योगीर्ज्योति सुरुचिहूर्तभुग्विभु रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुद्भुग्भोक्ता सुखदो नैकजो अग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमभूद्भूतः सनातनतमः कपिलः कपिरवेयः स्वस्तिधः स्वस्तिकृत् स्वस्ति स्वस्तिभुस्तस्ति दक्षिणः आरौद्रः कुण्डलीचक्री विक्रम्यूर्जितशासनः शब्दातिघः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणाक्षमिणान्वरः विद्वत्तयो वीतभया पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृत्यः पुण्यो दुःस्वप्नशासनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीर्जी मन्युर्भूर्यमापः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनार्दिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः अधरा नीलयो अधाता पुष्पहास प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदा प्रणवपनः प्रमाणं प्राणनिलयः प्राणर्भूत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञागो यज्ञवाहनः यज्ञभृद यज्ञकृद यज्ञी यज्ञभृग यज्ञसाधनः यज्ञान्तकृद यज्ञगुह्य मन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखाण सामगायनः देवकीनन्दनः स्रष्टा क्षितिशः पापनाशनः शङ्खबृहन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः ॐ नम इति वनमाली गदी शार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति उत्तरन्यासः भीष्म उवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यनामशेषं प्रकीर्तिमं य इदं शृणुयान्नित्यं यस्यति परिकीर्तयेत् नाशुभं प्राप्नुयात् कीर्तिश्चेत्सो अमुत्रेह च मानवः वेदान्तको ब्राह्मणः स्यात्क्षत्रिये विजयी भवेत् वैश्योधनसमृद्धः स्याच्छूद्र सुखमवाप्नुयात् धर्मार्थी प्राप्नुयार्धर्मार्थे चार्थमाप्नुयात् कामनवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमानं यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रवासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलः श्रेयमवाप्नोति श्रेयः प्राप्नोत्यन्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युक्तिमान् बलरूप गुणान्वितः रोगार्तो मुच्यते रोगाद्वतो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येदापन्न आपदः
दुर्गाण्यतितरन्त्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनं न वासुदेवभक्तानामशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधि भयं नैवोपजायते इमस्तवमधियानः श्रद्धाभक्तिसमन्वितः युज्येतात्मसुखशान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृत्पुण्याना भक्ताना पुरुषोत्तमे दौसचन्द्रार्कनक्षत्रा कन्दिशो भूर्महो दधि वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्व स यक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इंद्रियाणि मनोबुद्धि सत्वं तेजो बलं धृति वासुदेवात्मकान्याहु क्षेत्रं क्षेत्रज्ञेव च सर्वागमाणामाचारं प्रथमं परिकल्प्यते आचारप्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धावतः जङ्गमाजङ्गमचेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा संज्ञं विद्याशिल्पादिकर्म च वेदाशास्त्राणि विद्याणे मत्सर्वजनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान्वाप्य भूतात्मा भुक्ते विश्वभुगव्यः इमं स्तव भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्येच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्ष न ये यन्ति पराभवम् ॐ नम इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन श्रीभगवानुवाच यौमानाम सहस्रेण स्तोतुमिच्छति पाण्डव सोह अमेकेन श्लोकेन स्तुत एव न संशयः ॐ नम इति व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतानि वासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तुत ॐ नम इति पार्वती उवाच केनोपायेन लघुना विष्णोर्नामसहस्रकं पठ्यते पण्डितनित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीरामनाम वरानन ॐ नम इति ब्रह्मोवाच नमो अस्त्वनन्ताय सहस्रमूर्तये सहस्रपादक्षिरीक्षरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नम ॐ नम इति ॐ तत्सदिति श्रीमहाभारते शतसहस्रसंहिताय वैयासिक्यामानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रम् संजय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिध्रुवानितिर्मतिर्मम् श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मा ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ताविषण्णा शिलिताश्च भीता घोरेषु च व्याधिषु वर्तमानः सत्कीर्तेनारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति कायेन वाचा मनसेन्द्रियोर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यदं सकलं परस्मै नारायणेति समर्पयामि इति श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रम्
नामस्तोत्रं सम्पूर्णम्। ॐ तत्सत्। महाभारते अनुशासनपर्वणि अध्याय कृष्णार्पणमस्तु।